दशकम् 81 स्निग्धां मुग्धां सततमभितां लालयन् सत्यभामां यातो भूय सह खलु तया याज्ञसेनी विवाहं पार्थप्रीत्यै पुनरपि मनागास्थितो अस्ति पुर्यां शक्रप्रस्थं पुरमपि विभो संविताया गतो भूः सुभद्रां भद्रां भवदवरजां कौरवेणार्त्यमाणां त्वद्वाचा दामकृत गुहनामस्करी शक्रसूनुः तत्र कृतं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः तत्र क्रीडेणपि च यमुनाकोलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमः काण्डवप्रीणिताग्निः प्रातृतस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जगृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां ताम् बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरतते देवसन्दर्दनाद्याः तत्सोदर्या वरद भवत सापि पैतृष्वसेयी पार्थात्यैरप्यकृतलवणं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा सफरमवृताः लक्ष्मणां मद्रकर्ण्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोदत्वं सुरपतिगिरा भौमदुच्छेष्टितानि स्मृतायातं पक्षिप्रवरमधिरूढस्त्वमगमो वगर्णङ्के भामाम् उपवनमिवाराति भवनं विबिन्दन् दुर्गाणि त्रुटितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुता शोणितपुरम् मुरस्त्वां पञ्चास्यो जलदिवनमध्यादुदपदत् सचक्रे चक्रेण प्रदलितशिरा मंशु भवता चतुर्दन्दैः दन्दावलपतिभिरिन्दाणसमरं रताङ्गेण छित्त्वा नरकमकरोस्तीन नरकं स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिगैदनागा निजपुरं खलेन बद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनरा सिञ्च विपुलं भौमापाकृतकुण्डलं दददितेः दातुं प्रयातो दिवं शक्रात्यै मगितसमं दयितया द्युस्त्रीषु दत्तक्रिया कृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोषैदृश इति व्याख्यातुमेवा कृताः कल्पद्रुं सत्यभामा भवनभुवि सृजे द्व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारम् विहित बहुवपुः लालयन् केलिवेदैः आश्चर्यान् नारदालोकित विविधगतिः तत्र तत्रापि केः भूयः सर्वासु कुर्वन् दश दश तनयान् पाहि वातालयेश श्रीहरये नमः।